हरि हरि ओम नमो भगवते वासुदेवाय। अथ सप्तदशम अध्याय श्री सुक उवाच। यः पुरुरवस पुत्र आयुस्तस्य भवन सुतः नौ स क्षत्रवृद्धश्च रजिरम्भश्च वीर्यवान् अनेन इति राजेन्द्र श्रेणु क्षत्रवृद्धोन्वयम् क्षत्रवृद्धसुत स्यासन् सुहोत्रस्यात्मजास्त्रयः काश्यकुशो गृत्समद इति गृत्समदादभूत् शुनकः शौनको यस्य बहुरी च प्रवरो मुनिः काश्यस्य काश्यस्तत्पुत्रो राष्ट्रो दीर्घतमः पिता धन्वन्तरीर्दीर्घतमः आयुर्वेदप्रवर्तकः यज्ञभुग् वासुदेवां स स्मृतमात्रार्तिनाशनः तत्पुत्रः केतुमानस्य यज्ञे भीमरथस्ततः दिवो दासो दिवांस्तस्मात् प्रतर्दन इति स्मृतः स एव शत्रुजित् वत्स ऋतध्वज इति ऋतः यथा कुबलय अश्वेति प्रोक्तो लर्कादयस्ततः षष्टिवर्षसहस्राणि षष्टिवर्षशतानि च नारर्कादपरो राजन् मेदिनीं बुभुजे युवा अलर्कात् सन्ततिस्तस्मात् सुनिथोऽथ सुकेतनः धर्मकेतुः सुतस्तस्मात् सत्यकेतुरजायत धृष्टकेतुः सुतस्तस्मात् सुकुमारः क्षितीश्वरः वीतिहोत्रस्य भर्गोत् भार्गभूमिरभुनृपः इति मे काशयो भूपाः क्षत्रवृद्धान्वयायिनः रम्भस्य रभसः पुत्रो गम्भीरश्चाक्रियस्ततः तस्य क्षेत्रे ब्रह्मजज्ञे ऋणु शृणुवंशमनेः न सः शुद्धस्ततः शुचिस्तस्मात् त्रिककुलधर्मसारथिः ततः शान्तरयो यज्ञे कृतकृत्यः स आत्मवान् रजः पञ्चशतान्यासन् पुत्राणाममितौजसाम् देवैरभ्यर्थितो दैत्यान् हतेन्द्राया ददा दिवम् इन्द्रस्तस्मै पुनर्दत्त्वा गृहीत्वा चरणौ रजेः आत्मानमर्पयामास प्रह्लादाद्यरि शङ्कितः पितरि परते पुत्रा याचमानाय नो ददोः त्रिविष्टपं महेन्द्राय यज्ञभागान् समाददोः गुरुणा हूयमानेनो बलभीतितनयान् रजेः अवधिर्भ्रंसितान् मार्गान् न कश्चिदवशेषितः कुशात् प्रतिच्छात्र वृद्धात् सञ्जयस्तात् सुतो जयः ततः कृतः कृतस्यापि यज्ञेयः हर्यवनोः नृपः सः देवस्ततो हीनो जयसेनस्तु तत्सुतः संकृतिस्तस्य च जयः क्षत्रधर्म संकृतिस्तस्य च जयः क्षत्रधर्म महारथः क्षत्रवृद्धान्वया भूपः शृणुवंशं च नाहुषाद् इति श्रीमद्भागवतपुराणे पारमहंस्यां संहितायां नवमस्कन्धे चन्द्रवंशानुवर्णने सप्तदशोऽध्यायः श्रीहरये नमः। श्रीकृष्णगोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जीवे पिब स्वामित्वमेतदेव गोविन्द दामोदर माधवेति। श्री वृंदावन बिहारी लाल की जय। श्रीमद्भागवत महापुराण की जय। वैदिक सनातन धर्म की जय। जय जय श्री राधे श्याम।